श्रीमज्जगद्गुरु शङ्करभगवत्पूज्यपादाचार्यस्तवः मुदाकरेण पुस्तकम् दधानमीषरूपिणम् तथा परेण मुद्रिकाम् न विनाशिनी कुसुम्भवासावृतम् विभूतिभासि फालकम् नमामिशंकरं घनाशनेरतम् नमामि शङ्करम् गुरुम् पराशरात्मजप्रियम् पवित्रितक्षमातलम् प्रसन्नवक्त्रपङ्कजम् प्रपन्नलोकरक्षकम् प्रकाशिताद्वितीय तत्त्वमाश्रयामि देशिकम् सुधाशुशेखराचक सुधींद्र स्य पादुक सुतादिमोनाशक सुशा दातिदायक वेद पारक सहस्र सूर्य भासुर सदा भजा शंकर यमेन्द्र चक्रवर्तिनम् यमादियोग वेदिनम् यथार्थ तत्त्वबोधकम् यमान्तकात्मजार्चकम् यमेव मुक्तिकाङ्क्षय समाश्रयन्ति सज्जनाः न माम्यघम् सदा गुरुम् तमेव शङ्कराभिधम् स्वबाल्य एव निर्भरम् य आत्मनो दयालुताम् दरिद्र विप्र मन्दिरे प्रदर्श्य विस्मयाम् बुधो नियमजयेत् समान् जनान् स एव सदा गतिर्ममा यदीय पुण्यजन्मना प्रसिद्धिमापकालति यदीयशिष्यताम्रजन् सकोटकोऽपि पप्रथे य एव सर्वदेहिनाम् विमुक्तिमार्गदर्शको नराकृतिम् सदाशिवम् तमाश्रयामि सद्गुरुम् सनातनस्य वर्त्मनः सदैव पालनाय यः चतुर्दिशासु सम्मठान् चकारलोक विश्रुता विभाण्डकात्मजाश्रमादिषु स्थलेषु पावनान् तमेव लोक शङ्करम् नमामि शङ्करम् गुरुम् यदीयहस्तवारि जात सुप्रतिष्ठिता सती प्रसिद्ध शृङ्गभूधरे सदा प्रशान्ति भासुरे स्वभक्तपालनौरता विराजते हि शारदा स शङ्करः कृपा निधि करोतु मामनेन सम् इमम् स्तबम् जगद्गुरोर्गुणानुवर्णनात्मकम् समादरेण यः पठेदनन्यभक्तिसंयुतः संयुतः समाप्नुया समीहितम् मनोरथम् न रोचिरात् दयानि देश शङ्करस्य सद्गुरो प्रसादतः शङ्करस्य सद्गुरो प्रसादतः